श्रीमद्वाल्मीकि रामायणम् अरण्यकाण्डम् 31 सर्गः। तरमाणः ततो गत्वा जनस्थानात् अकम्पनः प्रविश्य लङ्कां वेगेन रावणं वाक्यमब्रवीत्। जनस्थानस्थिता राजन् राक्षसा बहवः हताः, करश्च निगतः संख्ये कथञ्चित् अहमागतः। एवमुक्तः दशग्रीवः क्रुद्धः संरक्तलोचनः अकम्पनम् उवाच इदं निर्दहन्निव तेजसा केन भीमं जनस्थानं हतं मम परासुना। को हि सर्वेषु लोकेषु गतिं न अधिगमिष्यति। न हि मे विप्रियं कृत्वा शक्यं भगवता सुखं प्राप्तुं वैश्रवणेन अपि न मयेन च विष्णुना। कालस्य चापि अहं कालः दहेयम् अपि पावकं मृत्युं मरणधर्मेण संयोजयितुम् उत्सहे। तवातस्य तरसा वेगं निगन्तुम् अपि च उत्सहे दहेयम् अपि संक्रुद्धः तेजसा आदित्यपावकौ। तथा क्रुद्धं दशग्रीवं कृत अञ्जलिः अकम्पनः भयात् संदिग्धया वाचा रावणं याचते अभयं। दशग्रीवः अभयं तस्मै प्रददौ रक्षसांवरः। स विस्रब्धः अब्रवीत् वाक्यम् असन्दिग्धम् अकम्पनः। पुत्रः दशरथस्य आस्ते सिंहसंहननः युवा रामः नाम महास्कन्दः वृत्त आयत महाभुजः श्यामः पृथुयशाः श्रीमान् अतुल्यबलविक्रमः। हतः तेन जनस्थाने करश्च सगदूषणः। अकम्पनवचः श्रुत्वा रावणः राक्षसाधिपः नागेन्द्र इव निःश्वस्य इदं वचनमब्रवीत्। स सुरेन्द्रेण संयुक्तः रामः सर्व अमरैः सह उपयातः जनस्थानं ब्रूहि कच्चित् अकम्पन। रावणस्य पुनर्वाक्यं निशम्य तदकम्पनः आचचक्षे बलं तस्य विक्रमं च महात्मनः। रामो नाम महातेजाः श्रेष्ठः सर्वधनुष्मतां दिव्य अस्त्रगुणसम्पन्नः परं धर्मं गतो युधि। तस्य अनुरूपः बलवान् रक्ताक्षः दुन्दुभिस्वरः कनीयान् लक्ष्मणः भ्राता राकाशशिनिभ आननः। स तेन सह संयुक्तः पावकेन अनिलः यथा श्रीमान् राजवरः तेन जनस्थानं निपातितं। नैव देहा महात्मानः न अत्र कार्या विचारणा। शरारामेण तु उत्सृष्टा रुक्मपुङ्काः पतत्रिणः सर्पाः पञ्चानना भूत्वा भक्षयन्ति स्म राक्षसान्। येन च गच्छन्ति राक्षसा भयकर्षिताः तेन स्म पश्यन्ति राममेव अग्रतः स्थितम्। इत्थं विनाशितं तेन जनस्थानं तव अनग। अकम्पनवचः श्रुत्वा रावणः वाक्यमब्रवीत् गमिष्यामि जनस्थानं रामं हन्तुं सलक्ष्मणम्। अत एव मुक्ते वचने प्रोवाच इदम् अकम्पनः शृणु राजन् यथावृत्तं रामस्य बलपौरुषम्। असाध्यः कुपितः रामः विक्रमेण महायशाः आपगायाः तु पूर्णाया वेगं परिहरेत् शरैः। स तारग्रहनक्षत्रं नभश्चापि अवसादयेत्। असौ सा रामस्तु सीदन्तीं श्रीमान् अभ्युद्ये महीं भित्त्वा वेलां समुद्रस्य लोकान् आप्लावयेत् विभुः। वेगं वापि समुद्रस्य वायुं वा विदमेत् शरैः संहृत्य या वा पुनर्लोकान् विक्रमेण महायशाः। शक्तः श्रेष्ठः स पुरुषः स्रष्टुं पुनरपि प्रजाः। न हि रामः दशग्रीवशक्यः जेतुं रणे त्वया रक्षसां वापि लोकेन स्वर्गः पापजनैरिव। न तं बध्यम् अहं मन्ये सर्वदेवासुरैः अपि। अयं तस्य वधोपायः तन्मम एकमनाः शृणु। भार्या तस्य उत्तमा लोके सीता नाम सुमध्यमा श्यामा समविभक्त अङ्गी श्रीरत्नं रत्नभूषिता। नैव देवी न गन्धर्वी न अप्सरा न च पद्मगी तुल्या सीमन्तिनी तस्या मानुषी तु कुतो भवेत्। तस्य अपहर भार्यां तं प्रमथ्य महावने सीतया रहितः रामः न चैव हि भविष्यति। अरोचयत तद्वाक्यं रावणः राक्षसाधिपः चिन्तयित्वा महाबाहुः अकम्पनम् उवाचः भाडं कल्यं गमिष्यामि हि एकः सारथिना सह आनेष्यामि च वैदेहीम् इमां हृष्टः महापुरीं। तदेवम् उक्त्वा प्रययौ करयुक्तेन रावणः रथेन आदित्यवर्णेन दिशः सर्वाः प्रकाशयन्। स रथः राक्षसेन्द्रस्य नक्षत्रपतगः महान् चञ्चूर्यमाणः शुशुभे जलदे चन्द्रमा इव। स दूरे च आश्रमं गत्वा ताटकेयम् उपागमत्। मारीचेन
अर्चितः राजा भक्ष्यभोज्यैः अमानुषैः तं स्वयं पूजयित्वा तु आसनेन उदकेन च अर्थ उपहितया वाचा मारीचः वाक्यमब्रवीत् कच्चित् स कुशलं राजन् लोकानां राक्षसाधिप आशङ्केन अधिजाने त्वं यतः तूर्णम् उपागतः एवमुक्तः महातेजा मारीचेन स रावणः ततः पश्चादिदं वाक्यम् अब्रवीत् वाक्यकोविदः आरक्षकमेव हतः तात रामेण क्लिष्टकारिणा जनस्थानम् अवध्यं तत् सर्वं युधि निपातितं तस्य मे कुरु साचिव्यं तस्य भार्यापहरणे राक्षसेन्द्र वचः श्रुत्वा मारीचः वाक्यमब्रवीत् आख्याता केन वा सीता मित्ररूपेण शत्रुणा त्वया राक्षसशार्दूल को नु नन्दति नन्दितः सीताम् इह आनयस्व इति को अब्रवीत् ब्रवीहि मे रक्षो लोकस्य सर्वस्य कः शृङ्गं चेतुमिच्छति प्रोत्साहयति यश्च त्वां स च शत्रुः असंशयम् आशीविषमुखात् दंष्ट्राम् उद्धर्तुं च इच्छति त्वया कर्मणा अनेन केन असि कापतं प्रतिपादितः सुखसुप्तस्य ते राजन् प्रकृतं केन मूर्धनि विशुद्धवंश अभिजन अग्रहस्थ तेजोमदः संस्थित दोहो विषाणः उदीक्षितं रावण न इह युक्तः स संयुगे राघवगन्धहस्ति असौ रणान्तस्थितिः स्थितिसन्धिबालः विदग्धरक्षो मृगः नृसिंहः सुप्तः त्वया बोधयितुं न शक्यः शराङ्गपूर्णः निशित असि दंष्ट्रः चाप अपहारे भुजवेगपङ्खे शर ऊर्मिमाले सुमख आहव ओगे न रामपाताळमुखे अतिघोरे प्रस्कन्दितुं राक्षसराजयुक्तं प्रसीद लङ्केश्वर राक्षसेन्द्र लङ्कां प्रसन्नः भव साधु गच्छ त्वं स्वेषु दारेषु रमस्व नित्यं रामः स भार्यः रमतां वनेषु एवमुक्तः दशग्रीवः मारीचेन स रावणः न्यवर्तत पुरीं लङ्कां विवेश च गृहोत्तमम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 31 सर्गः सीतारामाभ्यां नमः 32 सर्गः ततः शूर्पणखा दृष्ट्वा सहस्राणि 14 हतानि एकेन रामेण रक्षसां भीमकर्मणां दूषणं च करं चैव हतं त्रिशिरसं रणे दृष्ट्वा पुनर्महानादान्ननाद जलदोपमा सा दृष्ट्वा कर्म रामस्य कृतम् अन्यैः दुष्करं जगाम परम उद्विग्ना लङ्कां रावणपालितां सा ददर्श विमान अग्रे रावणं दीप्ततेजसम् उपोपविष्टं सचिवैः मरुद्भिः इव वासवम् आसीनं सूर्यसङ्काशे काञ्चने परमासने रुक्मवेदिगतं प्राज्यं ज्वलन्तम् इव पावकं देवगन्धर्वभूतानां ऋषीणां च महात्मनाम् अजेयं समरे घोरं व्याप्त आननम् इव अन्तकं देवासुरविमर्देषु वज्र अशरीकृत व्रणं य ऐरावत विषाण अग्रैः उत्कृष्ट किणवक्षसं विंशद्भुजं दशग्रीवं दर्शनीय परिच्छदं विशालवक्षसं वीरं राजलक्षणलक्षितं नद्दवैढूर्य सङ्काशं तप्तकाञ्चनभूषणं सुभुजं शुक्लदशनं महा आस्यं पर्वतोपमं विष्णुचक्रनिपातैश्च शतशः देवसंयुगे अन्यैः शस्त्रैः प्रहारैश्च महायुद्धेषु ताडितम् अकथ अङ्गैः समस्तैः तं देवप्रहरणैः तदा अक्षोभ्यानां समुद्राणां क्षोभणं क्षिप्रकारिणं चित्तारं पर्वत अग्राणां सुराणां च प्रमर्दनम् उच्छेतारं च धर्माणां परदार अभिमर्शनं सर्वदिव्य अस्त्रयो योक्तारं यज्ञविघ्नकरं सदा पुरीं भोगवतीं गत्वा पराजित्य च वासुकिं तक्षकस्य प्रियां भार्यां पराजित्य जहारयः कैलासं पर्वतं गत्वा विजित्य नरवाहनं विमानं पुष्पकं तस्य कामतं
कामगं वैजहारयः वनं चैत्ररथं दिव्यं नलिनीं नन्दनं वनं विनाशयति यः क्रोधात् देव उद्यानानि वीर्यकान् चन्द्रसूर्यौ महाभागौ उत्तिष्ठन्तौ परन्तपौ निवारयति बाहुभ्यां यः शिखरोपमः दशवर्षसहस्राणि तपस्तप्त्वा महावने पुरा स्वयंभुवे धीरः शिरांसि उपजहार यः देवदानवगन्धर्वपिशाचपतक उरगैः अभयं यस्य सङ्ग्रामे मृत्युतः मानुष्यात् ऋते मन्त्रैः अभिष्टुतं पुण्यम् अध्वरेषु द्विजातिभिः हविर्दानेषु यः सोमम् उपहन्ति महाबलः प्राप्तयज्ञहरं दुष्टं ब्रह्मग्नं कुरूरकारिणं कर्कशं निरनुक्रोशं प्रजानामहिते रथं रावणं सर्वभूतानां सर्वलोकभयावहं राक्षसी भ्रातरं क्रूरं सा ददर्श महाबलं तं दिव्यवस्त्राभरणं दिव्यमाल्य उपशोभितम् आसने सुपविष्टं तं काले कालमिव उद्यतं राक्षसेन्द्रं महाभागं पौलस्त्य कुलनन्दनम् उपगम्य ब्रवीत् वाक्यं राक्षसी भयविह्वला रावणं शत्रुहन्तारं मन्त्रिभिः परिवारितं तमब्रवीत् दीप्तविशाललोचनं प्रदर्शयित्वा भयलोभमोहिता सुदारुणं वाक्यमभीतचारिणी महात्मना शूर्पणखा विरूपिता। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 32 सर्गः। सीतारामाभ्यां नमः। 33 सर्गः। ततः शूर्पणखा दीना रावणं लोकरावणम् अमात्यमध्ये संक्रुद्धा परुषं वाक्यमब्रवीत् प्रमत्तः कामभोगेषु स्वैरवृत्तः निरङ्कुशः समुत्पन्नं भयं घोरं बोद्धव्यं न अवबुध्यसे सक्तं ग्रामेषु भोगेषु कामवृत्तं महीपतिं लब्धुं न बहुल्मन्यन्ते श्मशन अग्निम् इव प्रजाः स्वयं कार्याणि यः कालेन अनुतिष्ठति पार्थिवः स तु वै सह राज्येन तैश्च कार्यैः विनश्यति अयुक्तचारं दुर्दर्शम् अस्वाधीनं नराधिपं वर्जयन्ति नराः दूरात् नदीपङ्कम् इव द्विपाः येन रक्षन्ति विषयम् अस्वाधीनं नराधिपाः तेन वृद्धया प्रकाशन्ते गिरयः सागरे यथा आत्मवद्भिः विगृह्य त्वं देवगन्धर्वदानवैः अयुक्तचारः चपलः कथं राजा भविष्यसि त्वं तु बालस्वभावश्च बुद्धिहीनश्च राक्षस ज्ञातव्यं तत् न जानीषे कथं राजा भविष्यसि येषां चाराश्च कोशश्च नयश्च जयतांबर अस्वाधीनाः नरेन्द्राणां प्राकृतैः ते जनैः समाः यस्मात् पश्यन्ति दूरस्थान् सर्वान् अर्थान् नराधिपाः चारेण तस्मादुच्यन्ते राजानः दीर्घचक्षुषः अयुक्तचारं मन्ये त्वां प्राकृतैः सचिवैः युतः स्वजनं च जनस्थानं निहतं न अवबुध्यसे 14 रक्षसां भीमकर्मणां हतानि एकेन रामेण करश्च सगदूषणः त्रीणाम् अभयं दत्तं कृतक्षेमाश्च दण्डकाः दर्शितं च जनस्थानं रामेण अक्लिष्टकारिणा त्वं तु लुब्धः प्रमत्तश्च पराधीनश्च राक्षस विषये स्वे समुत्पन्नं यद्भयं न अवबुध्यसे तीक्ष्णम् अल्पप्रदातारं प्रमत्तं गर्वितं शठं व्यसने सर्वभूतानि न अभिधावन्ति पार्थिवम् अतिमानिनम् अग्राह्यम् आत्मसम्भावितं नरं क्रोधनं व्यसने हन्ति स्वजनः अपि नराधिपं न अनुतिष्ठति कार्याणि भयेषु न बिभेति च क्षिप्रं राज्याच्युतः दीनः तृणैः तुल्यः भवेदिह शुष्ककाष्ठैः भवेत् कार्यं लोष्टैः अपि च पांसुभिः न तु स्थानात् परिभ्रष्टैः कार्यं स्यात् वसुधाधिपैः उपभुक्तं यथा वासः स्रजः वा मृदिता यथा एवं राज्यात् परिभ्रष्टः समर्थो अपि निरर्थकः अप्रमत्तश्च यो राजा सर्वज्ञः विजितेन्द्रियः कृतज्ञः धर्मशीलश्च स राजा तिष्ठते चिरं नयनाभ्यां प्रसुप्तः वा जागर्ति नयचक्षुषा क्रोधप्रसादश्च स राजा पूज्यते जनैः त्वं तु रावण दुर्बुद्धिः गुणैः एतैः विवर्जितः यस्य ते अविदितः चारैः रक्षसां सुमहान् वदः अवनमन्ता विषयेषु सङ्गवान्
न देशकाल प्रविभागतत्त्ववित् अयुक्तबुद्धिः गुणदोषनिश्चये विपन्नराज्यः न चिरात् विपत्स्यसे इति स्वदोषान् परिकीर्तितांस्तथा समीक्ष्या बुद्ध्या क्षणदाचरेश्वरः धनेन दर्पेण फलेन च अन्वितः विचिन्तयामास चिरं स रावणः। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 33 सर्गः। सीतारामाभ्यां नमः। 34 सर्गः। ततः शूर्पणखां दृष्ट्वा ब्रुवन्तीं परुषं वचः अमात्यमध्ये संक्रुद्धः परिपप्रच्छ रावणः। कश्च रामः कथं वीर्यः किं रूपः किं पराक्रमः किमर्थं दण्डकारण्यं प्रविष्टश्च सुदुस्तरम् आयुधं किं च रामस्य येन ते राक्षसाः हताः करश्च निगतः संख्ये दूषणस्त्रिशिरः तथा तत्त्वं ब्रूहि मनोज्ञाङ्गी केन त्वं च विरूपिता इत्युक्ता राक्षसेन्द्रेण राक्षसी क्रोधमूर्छिता। ततो रामं यथा न्यायम् आख्यातुमुपचक्रमे दीर्घबाहुः विशालाक्षः क्षीरकृष्णाजिन अम्बरः कन्दर्पसमरूपश्च रामः दशरथात्मजः शक्रच्छापनिभं चापं विकृष्य कनकाङ्गदं दीप्तान् क्षिपति नाराचान् सर्पान् इव महाविशान् न आददानं शरान् घोरान् विमुच्यन्तं महाबलं न कार्मुकं विकर्षन्तं रामं पश्यामि संयुगे हन्यमानं तु तत्सैन्यं पश्यामि शरवृष्टिभिः इन्द्रेण इव उत्तमं सस्यम् आहतं तु अश्मवृष्टिभिः रक्षसाम्बीव वीर्याणां सहस्राणि 14 निगतानि शरैः तीक्ष्णैः तेन एकेन पदातिना अधिकमुहूर्तेन करश्च सह दूषणः ऋषीणाम् अभयं दत्तं कृतक्षेमाश्च दण्डकाः एका कथञ्चित् मुक्ताहं परिभूय महात्मना स्त्रीवदं शङ्कमानेन रामेण विदितात्मना भ्राता च अस्या महातेजा गुणस्तुल्यविक्रमः अनुरक्तश्च भक्तश्च लक्ष्मणः नाम वीर्यवान् अमर्षि दुर्जयो जेता विक्रान्तः बुद्धिमान् बली रामस्य दक्षिणो बाहुः नित्यं प्राणः बहिश्चरः रामस्य तु विशालाक्षी पूर्णेन्दु समत्सदृशानना धर्मपत्नी प्रिया नित्यं भर्तुः प्रियहिते रता सा सुकेशी सुनासोरु सुरूपा च यशस्विनी देवता इव वनस्य अस्य राजते श्रीः इव अपरा तप्तकाञ्चनवर्णाभा रक्ततुङ्गनखी शुभा सीता नाम वरारोहा वैदेही तनुमध्यमा नैव देवी न गन्धर्वी न यक्षी न च किन्नरी तथा रूपा मया नारी दृष्टपूर्वा महीतले यस्य सीता भवेत् भार्या यं च हृष्टा परिष्वजेत् अभिजीवेत् स सर्वेषु लोकेषु अपि पुरन्दरात् सा सुशीला वपुश्लाघ्या रूपेण अप्रतिमा भुवि तव अनुरूपा भार्या सा त्वं स तस्याः पतिः वरः तां तु विस्तीर्ण जगनां पीन उत्तुङ्गपयोदरां भार्यार्थे तु तव आनेतुम् उद्यता अहं वराननां विरूपितास्मि क्रूरेण लक्ष्मणेन महाभुज तां तु दृष्ट्वा अद्य वैदेहीं पूर्णचन्द्रनिभ आननां मन्मथस्य शराणां च त्वं विधेयः भविष्यसि यदि तस्याम् अभिप्रायः भार्यात्वे तव जायते शीघ्रम् उद्ध्रियतां पादः जयार्थम् इह दक्षिणः रोचते यदि ते वाक्यं मम एतत् राक्षसेश्वर क्रियतां निर्विशङ्केन वचनं मम राघव विज्ञाय येषाम् अशक्तिं च क्रियतां च महाबल सीता तव अनवद्याङ्गी भार्यात्वे राक्षसेश्वरः निशम्य रामेण शरैः जिग्मगैः कथान् जनस्थानगतान् निशाचरान् करं च दृष्ट्वा निहतं च दूषणं त्वम् अद्य कृत्यं प्रतिपत्तुम् अर्हसि। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 34 सर्गः। सीतारामाभ्यां नमः। 35 सर्गः। ततः शूर्पणखा वाक्यं तच्छ्रुत्वा रोमहर्षणं सचिवान् अभ्यनिज्ञाय कार्यं बुद्ध्वा जगामः तत्कार्यम् अनुगम्य अन्तः यथावत् उपलभ्य च दोषाणां च गुणानां च सम्प्रदार्य बलाबलम् इति कर्तव्यम् इत्येव कृत्वा निश्चयमात्मनः स्थिरबुद्धिः ततो रम्यां यानशालां जगामः यानशालां ततो गत्वा प्रच्छन्नं राक्षसाधिपः
सूतं संचोदयामास रथः संयुज्यतामिति। एवमुक्तः क्षणेन एव सारथिः लघुविक्रमः रथं संयोजयामास तस्य अभिमतम् उत्तमं कामगं रथमास्ताय काञ्चनं रत्नभूषितं पिशाचवदनैः युक्तं करैः कनकभूषणैः मेघप्रतिमनादेन स तेन धनदानुजः राक्षसाधिपतिः श्रीमान् ययौ नदनदीपतिं स श्वेतवालव्यजनः श्वेतच्छत्रः दशाननः स्निग्धवैडूर्य सङ्काशः तप्तकाञ्चनभूषणः दशग्रीवः विंशतिभुजः दर्शनीयपरिच्छदः त्रिदशारिः मुनीन्द्रघ्नः दशशीर्षम् इव अद्रिराट् कामगं रथमास्ताय शुशुभे राक्षसाधिपः विद्युन्मण्डलवान् मेघः स बलाक इव अम्बरे स शैलसागर अनूपं वीर्यवान् अवलोकयन् नानापुष्पफलैः वृक्षैः अनुकीर्णं सहस्रशः शीतमङ्गलतोयाभिः पद्मिनीभिः समन्ततः विशालैः आश्रमपदैः वेदिमद्भिः अलङ्कृतं कदली अटवी संशोभं नारिकेल उपशोभितं सालैः तालैः तमालैश्च तरुभिश्च सुपुष्पितैः अत्यन्तनियत आहारैः शोभितं परमऋषिभिः नागैः सुपर्णैः गन्धर्वैः किन्नरैश्च सहस्रशः जितकामैश्च सिद्धैश्च चारणैश्च उपशोभितम् आजैः वैकानसैः माशैः वालकिल्यैः मरीचिपैः दिव्य आभरणमाल्याभिः दिव्यरूपाभिः आवृतं क्रीडा रथविधिज्ञाभिः अप्सरोभिः सहस्रशः सेवितं देवपत्नीभिः श्रीमतीभिः उपासितं देवदानवसङ्गैश्च चरितं तु अमृत अशिभिः हंसक्रौञ्जप्लव आकीर्णं सारसैः सम्प्रसादितं वैडूर्यप्रस्तरं स्निग्धं सान्द्रं सागरतेजसा पाण्डुराणि विशालानि दिव्यमाल्ययुतानि च तूर्यगीत अभिजुष्टानि विमानानि समन्ततः तपसा जितलोकानां कामगान् अभिसम्पतन् गन्धर्व अप्सरश्चैव ददर्श दरदानुजः निर्यास रसमूलानां चन्दनानां सहस्रशः वनानि पश्यन् सौम्यानि घ्राण तृप्तिकराणि च अगरूणां च मुख्यानां वनानि उपवनानि च तक्कोलानां च जात्यानां फलिनां च सुगन्धिनां पुष्पाणि च तमालस्य गुल्मानि मरीचस्य च मुक्तानां च समूहानि शुष्यमाणानि तीरतः शैलानि प्रवरांश्चैव प्रवालनिचयांस्तथा काञ्चनानि च शृङ्गाणि राजतानि तथैव च प्रस्रवाणि मनोज्ञानि प्रसन्नानि अद्भुतानि च धनधान्य उपपन्नानि स्त्रीरत्नैः आवृतानि च हस्ति अश्वरथ गाढानि नगराणि विलोकयन् तं समं सर्वतः स्निग्धं मृदु संस्पर्शमारुतम् अनूपे सिन्धुराजस्य ददर्श त्रिदिवोपमं तत्र अपश्यत् स मेघाभं न्यग्रोधं मुनिभिः वृतं समन्तात् यस्य ताः शाखाः शतयोजनम् आयताः यस्य हस्तिनम् आदाय महाकायं च कच्छपं भक्षार्थं गरुडः शाखाम् आजगाम महाबलः तस्य तां सहसा शाखां भारेण पतगोत्तमः सुपर्णः पर्णबहुलां बभञ्ज अथ महाबलः तत्रैव वैकानसाः माषा वालकिल्याः मरीचिपाः आजाः बभूवुः धूम्राश्च सङ्गताः परमऋषयः तेषां दयार्थं गरुडः तां शाखां शतयोजनां भग्नाम् आदाय वेगेन तौ च उभौ गजकच्छपौ एकपादेन धर्मात्मा भक्षयित्वा तद् आमिषं निषादविषयं हत्वा शाकया पतगोत्तमः प्रहर्षम् अतुलं लेभे मोक्षयित्वा महामुनीन् स तु तेन प्रहर्षेण द्विगुणीकृतविक्रमः अमृत आनयनार्थं वै चकार मतिमान्मतिम् अयोजालानि निर्मत्य
भित्त्वा रत्नगृहं वरं महेन्द्रभवनात् गुप्तम् आजहार अमृतं ततः तं महर्षिगणैः जुष्टं सुपर्णकृतलक्षणं नाम्ना सुभद्रं व्यग्रोधं ददर्श धनदानुजः तं तु गत्वा परं समुद्रस्य नदीपतेः ददर्श आश्रममेकान्ते पुण्ये रम्ये वनान्तरे तत्र कृष्णाजिनधरं जटामण्डलधारिणं ददर्श नियताहारं मारीचं नाम राक्षसं स रावणः समागम्य विधिवत्तेन रक्षसा मारीचेन अर्चितः राजा सर्वकामैः अमानुषैः तं स्वयं पूजयित्वा च भोजनेन उदकेन च अर्थोपहितया वाचा मारीचः वाक्यमब्रवीत् कच्चित्ते कुशलं राजन् लङ्कायां राक्षसेश्वर केन अर्थेन पुनः त्वं वै तूर्णमेवैव आगतः एवमुक्तः महातेजा मारीचेन स रावणः ततः पश्चादिदं वाक्यम् अब्रवीत् वाक्यकोविदः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 35 सर्गः। सीतारामाभ्यां नमः। 36 सर्गः। मारीच श्रूयतां तात वचनं मम भाषतः आर्तोऽस्मि मम च आर्तस्य भवान् हि परमागतिः जानीषे त्वं जनस्थानं भ्राता यत्र करो मम दूषणश्च महाबाहुः स्वसा शूर्पणखा च मे त्रिशिरश्च महाबाहुः राक्षसः पिशिताशनः अन्ये च बहवः शूराः लब्धलक्षा निशाचराः वसन्ति मन्नियोगेन अधिवासं च राक्षसाः वादमाना महारण्ये मुनिर्ये धर्मचारिणः 14,000 रक्षसां भीमकर्मणां शूराणां लब्धलक्षाणां करचित्त अनुवर्तिनां ते तु इदानीं जनस्थाने वसमानाः महाबलाः सङ्गताः परम आयत्ताः रामेण सह संयुगे नानाशस्त्रप्रकरणाः करप्रमुखराक्षसाः तेन सञ्जातरोषेण रामेण रणमूर्धनि अनुक्त्वा परिशं किञ्चित् शरैः व्यापारितं धनुः 14,000 राक्षसाम् उग्रतेजसां निगतानि शरैः दीप्तैः मानुषेण पदादिना करश्च निगतः संख्ये दूषणश्च निपातितः हत्वा त्रिशिरसं चापि निर्भया दण्डकाः कृताः पित्रा निरस्तः क्रुद्धेन स भार्यः क्षीणजीवितः स हन्ता तस्य सैन्यस्य रामः क्षत्रियपांसरः अशीलः कर्कशः तीक्ष्णः मूर्खः लुब्धः अजितेन्द्रियः त्यक्तधर्मा तु अधर्म आत्मा भूतानाम् अहिते रतः येन वैरं विना अरण्ये सत्त्वम् आस्थाय केवलं कर्णनास अपहरेण भगिनी मे विरूपिता अस्य भार्यां जनस्थानात् सीतां सुरसुतोपमाम् आनयिष्यामि विक्रम्य सहायः तत्र मे भव त्वया हि अहं सहायेन पार्श्वस्थेन महाबल भ्रातृभिश्च सुरान् सर्वान् न अहम् अत्र अभिचिन्तये तत्सहायः भव त्वं मे समर्थो हि असि राक्षस वीर्ये युद्धे च दर्पे च न हि अस्ति सदृशः तव उपायतः महान् शूरः महामाया विशारदः एतदर्थम् अहं प्राप्तः त्वत्समीपं निशाचर शृणु कर्म साहाय्ये यत्कार्यं वचनात्मम सवर्णः त्वं मृगः भूत्वा चित्रः रजतबिन्दुभिः आश्रमे तस्य रामस्य सीतायाः प्रमुखे चर त्वां तु निःसंशयं सीता दृष्ट्वा तु मृगरूपिणं गृह्यताम् इति भर्तारं लक्ष्मणं च अभिदास्यति ततस्तयोः अपाये तु शून्ये सीतां यथा सुखं निराबाधः करिष्यामि राहुश्चन्द्रप्रभामिव ततः पश्चात् सुखं रामे भार्याहरणकर्षिते विश्रब्दं प्रहरिष्यामि कृतार्थेन अन्तरात्मना तस्य रामकथां श्रुत्वा मारीचस्य महात्मनः शुष्कं सम अभवत् वक्त्रं परित्रस्तः बभूव च ओष्ठौ परिलिखन् शुष्कौ नेत्रैः अनिमिषैः इव मृतभूत इव आर्तस्तु रावणं सम उदैक्षत स रावणं त्रस्तविषण्णचेता महावने रामपराक्रमज्ञः कृत अंजलिः तत्त्वम् उवाच वाक्यं हितं च तस्मै हितम् आत्मनश्च इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 36 सर्गः। सीतारामाभ्यां नमः। 37 सर्गः। तच्छ्रुत्वा राक्षसेन्द्रस्य वाक्यं वाक्यविशारदः प्रत्युवाच महातेजा मारीचः राक्षसेश्वरं सुलभाः पुरुषाः राजन् सततं प्रियवादिनः अप्रियस्य च
पथ्यस्य वक्ता श्रोता च दुर्लभः न नूनं बुध्यसे राम महावीर्यगुण उन्नतम् अयुक्तचारः चपलः महेन्द्र वरुणोपमम् अपि स्वस्ति भवेतात सर्वेषामपि राक्षसाम् अपि रामः न संकृतः कुर्यात् लोकान् अराक्षसान् अपि ते जीवित अन्ताय न उत्पन्ना जनकात्मजा अपि सीता निमित्तं च न भवेद् व्यसनं महत् अपि त्वाम् ईश्वरं प्राप्य कामवृत्तं निरङ्कुशं न विनश्येत् पुरी लङ्का त्वया सराक्षसा त्वद्विदः कामवृत्तः हि दुःशीलः पापमन्त्रितः आत्मानं स्वजनं राष्ट्रं स राजा हन्ति दुर्मतिः न च पित्रा परित्यक्तः न अमर्यादः कथञ्चन न लुब्धः न च दुःशीलः न च क्षत्रियपांसनः न च धर्मगुणैः हीनः कौसल्यानन्दवर्धनः न च तीक्ष्णः हि भूतानां सर्वभूतहिते रतः वञ्चितं पितरं दृष्ट्वा कैकेय्या सत्यवादिनं करिष्यामि इति धर्मात्मा ततः प्रव्रजितः वनं कैकेय्याः प्रियकामार्थं पितुः दशरथस्य च हित्वा राज्यं च भोगांश्च प्रविष्टः दण्डकावनं न रामः कर्कशः तात न अविद्वान् न अजितेन्द्रियः अनृतं न श्रुतं चैव न एव त्वं वक्तुमर्हसि रामः विग्रहवान् धर्मः साधु सत्यपराक्रमः राजा सर्वस्य लोकस्य देवानामिव वासवः कथं नु तस्य वैदेहीं रक्षितां स्वेन तेजसा इच्छसे प्रसभं हर्तुं प्रभाम् इव विवस्वतः शर अर्चिषम् अनादृश्यं चापखड्ग इन्धनं रणे रामाग्निं सहसा दीप्तं न प्रवेष्टुं त्वमर्हसि धनुर्व्यादितदीप्तास्यं शरार्चिषम् अमर्शनं चापबाणधरं तीक्ष्णं शत्रुसेन अपहारिणं राज्यं सुखं च संत्यज्य जीवितं चेष्टमात्मनः न अत्यासादयितुं तात राम अन्तकम् इह अर्हसि अप्रमेयं हि तत्तेजः यस्य सा जनकात्मजा न त्वं समर्थः तां हर्तुं रामचाप आश्रयां वने तस्य वै नरसिंहस्य सिंह उरस्कस्य भामिनी प्राणेभ्यः अपि प्रियतरा भार्या नित्यम् अनुव्रता न सा दर्शयितुं शक्या मैथिली ओजस्विनः प्रिया दीप्तस्य एव हुताशस्य शिखा सीता सुमध्यमा किम् उद्यमं व्यर्थम् इमं कृत्वा ते राक्षसाधिप दृष्टश्चेत् त्वं रणे तेन तद् अन्तम् उपजीवितं जीवितं च सुखं चैव राज्यं चैव सुदुर्लभं यदि इच्छसि चिरं भोक्तुं मा कथा राम विप्रियं स सर्वैः सचिवैः सार्धं विभीषणपुरस्कृतैः मन्त्रयित्वा च धर्मिष्ठैः कृत्वा निश्चयमात्मनः दोषानां च गुणानां च सम्प्रदार्य बलाबलम् आत्मनश्च बलं ज्ञात्वा राघवस्य च तत्त्वतः हितं हि तव निश्चित्य क्षमं त्वं कर्तुमर्हसि अहं तु मन्ये तव न क्षमं रणे समागमं कौसलराजसूनुना इदं हि भूयः शृणुवाक्यमुत्तमं क्षमं च युक्तं च निशाचराधिप इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 37 सर्गः सीतारामाभ्यां नमः 38 सर्गः कदाचिदपि अहं वीर्यात् पर्यटन् पृथिवीमिमां बलं नगसहस्रस्य धारयन् पर्वतोपमः नीलजीमूतसङ्काशः तप्तकाञ्चनकुण्डलः भयं लोकस्य जनयन् किरीटी परिगायुधः व्यचरन् दण्डकारण्यं ऋषिमांसानि भक्षयन् विश्वामित्रः तधर्मात्मा मद्वित्रस्तः महामुनिः स्वयं गत्वा दशरथं नरेन्द्रम् इदम् अब्रवीत् अयं रक्षतु मां रामः पर्वकाले समाहितः मरीचान् मे भयं घोरं समुत्पन्नं नरेश्वर इत्येवम् उक्तः धर्मात्मा राजा दशरथः तदा प्रत्युवाच महाभागं विश्वामित्रं महामुनिम् ऊनद्वादश वर्षो अयम् अकृत अस्त्रश्च राघवः कामं तु मम तत्सैन्यं मया सह गमिष्यति बलेन चतुरङ्गेण स्वयम् एत्य निशाचरं वदिष्यामि मुनिश्रेष्ठ शत्रुं तव यथा ईप्सितम् एवमुक्तः स तु मुनिराजानमिदमब्रवीत् रामात् अन्यत् बलं लोके पर्याप्तं तस्य रक्षसः देवतानामपि भवान् समरेषु अभिपालकः आसीत् तव कृतं कर्म त्रिलोकविदितं नृप काममस्ति महत्सैन्यं तिष्ठतु इह परन्तप बालः अपि एष महातेजा समर्थस्य निग्रहे
समर्थः तस्य निग्रहे गमिष्ये राममादाय स्वस्ति ते अस्तु परन्तप इत्येवम् उक्त्वा स मुनिः तम् आदाय नृपात्मजं जगाम परमप्रीतः विश्वामित्रः स्वम् आश्रमं तं तदा दण्डकारण्ये यज्ञम् उद्दिश्य दीक्षितं बभूव उपस्थितः रामः चित्रं विस्मारयन् धनुः अजातव्यञ्जनः श्रीमान् बालश्यामः शुभ ईक्षणः एकवस्त्रधरः धन्वी शिखी कनकमालया शोभयन् दण्डकारण्यं दीप्तेन स्वेन तेजसा अदृश्यत तदा रामः बालचन्द्र इव उदितः ततो अहं मेघसङ्काशः तप्तकाञ्चनकुण्डलः बलिदत्तवरः दर्पात् आजगाम आश्रम अन्तरं तेन दृष्टः प्रविष्टो अहं सहसा एव उद्यत आयुधः मां तु दृष्ट्वा धनुः सज्यम् असम्भ्रान्तः चकारः अवजानन् अहं मोहात् बालो अयमिति राघवं विश्वामित्रस्य तां वेदिम् अभ्यदामं कृतत्वरः तेन मुक्तः ततो बाणः शितः शत्रुनिबर्हणः तेन अहं ताडितः क्षिप्तः समुद्रे शतयोजने न इच्छता तात मां हन्तुं तदा वीरेण रक्षितः रामस्य शरवेगेन निरस्तः भ्रान्तचेतनः पातितो अहं तदा तेन गम्भीरे सागर अम्बसि प्राप्य संज्ञां चिरात् तात लङ्कां प्रति गतपुरी एवमस्मि तदा मुक्तः सहायः ते निपातिताः अकृत अस्त्रेण रामेण बालेन अक्लिष्टकर्मणा तन्मया वार्यमाणस्तु यदि रामेण विग्रहं करिष्यसि आपदं घोरं क्षिप्रं प्राप्य न शिष्यसि क्रीडारति विधिज्ञानं समाज उत्सवदर्शिनां रक्षसां चैव सन्तापम् अनर्थं च आहरिष्यसि हर्म्यप्रासादसम्बादां नानारत्नविभूषितां द्रक्ष्यसि त्वं पुरीं लङ्कां विनष्टां मैथिलीकृते अकुर्वन्तः अपि पापानि शुचयः पापसंशयात् परपापैः विनश्यन्ति मत्स्या नागह्रदे यथा दिव्यचन्दन दिग्धाङ्गान् दिव्य आभरणभूषितान् द्रक्ष्यसि अभिहतान् भूमौ तव दोषात् तु राक्षसान् हृतदारान् सदारांश्च दश विद्रवतो दिशः हतशेषान् अशरणान् द्रक्ष्यसि त्वं निशाचरान् शरजालपरिक्षिप्ताम् अग्निज्वालासमावृतां प्रदग्धभवनां लङ्कां द्रक्ष्यसि त्वम् असंशयं परदार अभिमर्शात् न अन्यत् पापतरं महत् प्रमदानां सहस्राणि तव राजन् परिग्रहे भव स्वदारनिरतः स्वकुलं रक्ष राक्षसान् मानं वृद्धिं च राज्यं च जीवितं चेष्टमात्मनः कळत्राणि च सौम्यानि मित्रवर्गं तथैव च यदि इच्छसि चिरं भोक्तुं मा कृता रामविप्रियं निवार्यमाणः सुहृदा मया वृषं प्रसख्य सीतां यदि दर्शयिष्यसि गमिष्यसि क्षीणबलः सबान्धवः यमक्षयं रामशर अस्तजीवितः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 38 सर्गः सीतारामाभ्यां नमः 39 सर्गः एवमस्मि तदा मुक्तः कथञ्चित्तेन संयुगे इदानीमपि यद्वृत्तं तच्छृणुष्व यदुत्तरं राक्षसाभ्याम् अहं द्वाभ्यां निर्विण्णः तथा कृतः सहितः मृगरूपाभ्यां प्रविष्टः दण्डकावने दीप्तजिह्वः महादंष्ट्रः तीक्ष्णशृङ्गः महाबलः व्यचरन् दण्डकारण्यं मांसभक्षकः महामृगः अग्निहोत्रेषु तीर्थेषु चैत्यवृक्षेषु रावण अत्यन्तघोरः व्यचरन् तापसान् तान् प्रदर्शयन् निगत्य दण्डकारण्ये तापसान् धर्मचारिणः रुधिराणि पिबन्स्तेषां तन्मांसानि च भक्षयन् ऋषिमांस अशनः क्रूरः त्रासयन् वनगोचरान् तदा रुधिरमत्तः अहं व्यचरं दण्डकावनं तदा अहं दण्डकारण्ये विचरन् धर्मदूषकः आसादयं तदा रामं तापसं धर्ममाश्रितं वैदेहीं च महाभागां लक्ष्मणं च महारथं तापसं नियत आहारं सर्वभूतहिते रथं स अहं वनगतं रामं परिभूय महाबलं तापसः अयम् इति ज्ञात्वा पूर्वैः वैरम् अनुस्मरन् अभ्यदावं सुसंक्रुद्धः तीक्ष्णशृङ्गः मृगाकृतिः जिगांसुः अकृतप्रज्ञः तं प्रहारम् अनुस्मरन्
तेन त्यक्ताः त्रयो बाणाः क्षिताः शत्रुनिबर्हणाः विकृष्य सुमहच्चापं सुपर्ण अनिलतुल्यगाः ते बाणाः वज्रशङ्काशाः सुघोरा रक्तभोजनाः आजग्मुः सहिताः सर्वे त्रयः सन्नतपर्वणः पराक्रमज्ञः रामस्य षटः दृष्टभयः पुरा सम् उत्क्रान्तस्ततो मुक्तः तौ उभौ राक्षसौ हतौ शरेण मुक्तौ रामस्य कथञ्चित् प्राप्य जीवितम् इह प्रव्राजितः युक्तः तापसो अहं समाहितः वृक्षे वृक्षे हि पश्यामि चीरकृष्ण अजिन अम्बरं गृहीतधनुषं रामं पाशहस्तम् इव अन्तकम् अपि रामसहस्राणि भीतः पश्यामि रावण रामभूतम् इदं सर्वम् अरण्यं प्रतिभाति मे राममेव हि पश्यामि रहिते राक्षसेश्वर दृष्ट्वा स्वप्नगतं रामम् उद्भ्रमामि विचेतनः रकार आदीनि नामानि रामः तत्र रामत्रस्तस्य रावण रत्नानि च रथाश्चैव वित्रासं जनयन्ति मे अहं तस्य प्रभावज्ञः न युद्धं तेन ते क्षमं बलिं वा नमुचिं वापि हन्यात् हि रघुनन्दनः रणे रामेण युद्धस्व क्षमां वा कुरु रावण न ते रामकथाकार्या यदि मां द्रष्टुमिच्छसि बहवः साधवः लोके युक्ताः धर्ममनुष्ठिताः परेषाम् अपराधेन विनष्टाः सपरिच्छदाः सो अहं पर अपराधेन विनशेयं निशाचर कुरु यत्ते क्षमं तत्त्वम् अहं त्वां न अनुयामि वै रामश्च हि महातेजा महासत्त्वः महाबलः अपि राक्षसलोकस्य भवेदन्तकरो अपि हि यदि शूर्पणखा हेतोः जनस्थानगतः करः अतिवृत्तः हतः पूर्वं रामेण अक्लिष्टकर्मणा अत्र ब्रूहि यथा तत्त्वं को रामस्य व्यतिक्रमः इतं वचो बन्धुहित अर्तिना मया यथा उच्यमानं यदि न अभिपत्स्यसे स बान्धवः त्यजसि जीवितं रणे हतो अद्य रामेण शरैः जिग्मगैः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 49 सर्गः सीतारामाभ्यां नमः। 40 सर्गः मारीचस्य तु तद्वाक्यं क्षमं युक्तं च रावणः उक्तः न प्रतिजग्राह मर्तुकाम इव औषधं तं पत्यहितवक्तारं मारीचं राक्षसाधिपः अब्रवीत् परुषं वाक्यम् अयुक्तं कालचोदितः दुष्कुल एतद् अयुक्तार्थं मारीच मयि कथ्यते वाक्यं निष्फलम् अत्यर्थं बीजम् उक्तम् इव ऊषरे वाक्यैः न तु मां शक्यं भेत्तुं रामस्य संयुगे मूर्खस्य पापशीलस्य मानुषस्य विशेषतः यः त्यक्त्वा सुहृदः राज्यं मातरं पितरं तदा स्त्रीवाक्यं प्राकृतं श्रुत्वा वनम् एकपदे गतः अवश्यं तु मया तस्य संयुगे करघातिनः प्राणैः प्रियतरा सीता कर्तव्या तव सन्निधौ एवं मे निश्चिता बुद्धिः हृदि मारीच विद्यते न व्यावर्तयितुं शक्या स इन्द्रैः अपि सुरासुरैः दोषं गुणं वा सम्पृष्टः त्वम् एवं वक्तुमर्हसि अपायं वा उपायं वा कार्यस्य अस्य विनिश्चये सम्पृष्टेन तु वक्तव्यं सचिवेन विपश्चिता उद्यत अञ्जलिना राज्ञः यः इच्छेद् भूतिमात्मनः वाक्यम् अप्रतिकूलं तु मृदुपूर्वं शुभं हितम् उपचारेण वक्तव्यः युक्तं च वसुधाधिपः स अवमर्दं तु यद्वाक्यम् अथवा हितमुच्यते न अभिनन्देत तद्राजा मानार्ति मानवर्जितं पञ्चरूपाणि राजानः धारयन्ति अमितवोजसः अग्नेः इन्द्रस्य सोमस्य यमस्य वरुणस्य च औष्ण्यं तथा विक्रमं च सौम्यं दण्डं प्रसन्नतां धारयन्ति महात्मानः राजानः क्षणदाचर तस्मात् सर्वासु अवस्थासु मान्या पूज्याश्च नित्यदा त्वं तु धर्मम् अविज्ञाय केवलं मोहसमाश्रितः अभ्यागतं तु दौरात्म्यात् परुषं वदसि ईदृशं गुणदोषौ च न पृच्छामि क्षेमं च आत्मनि राक्षस मया उक्तम् अपि च एतावत् त्वां प्रति अमितविक्रमः अस्मिन्स्तु स भवान् कृत्ये साहाय्यं कर्तुमर्हसि शृणु तत्कर्मं साहाय्ये यत्कार्यं वचनात्मः सवर्णः त्वं मृगः भूत्वा चित्रः रजतबिन्दुभिः आश्रमे तस्य रामस्य सीताया प्रमुखेच्छर प्रलोभयित्वा वैदेहीमिता इष्टं गन्तुमर्हसि त्वां हि मायामयं दृष्ट्वा काञ्चनं जातविस्मया आनय येनम् इति क्षिप्रं रामं वक्ष्यति मैथिली
अपक्रान्ते च काकुस्ते दूरं गत्वा अपि उदाहर हासीते लक्ष्मण इति एवं रामवाक्य अनुरूपकं तच्छ्रुत्वा रामपदवीं सीतया च प्रचोदितः अनुगच्छति सम्भ्रान्तः सौमित्रिः अपि सौहृदात् अपक्रान्ते च काकुस्ते लक्ष्मणे च यथा सुखम् आहरिष्यामि वैदेहीं सहस्राक्षः शचीम् इव एवं कृत्वा तु इदं कार्यं यथा इष्टं गच्छ राक्षस राज्यस्य अर्धं प्रदास्यामि मारीच तव सुव्रत गच्छ सौम्य शिवं मार्गं कार्यस्य अस्य विवृद्धये अहं तु अनुगमिष्यामि स रथः दण्डकावनं प्राप्य सीताम् अयुद्धेन वञ्चयित्वा तु राघवं लङ्कां प्रति गमिष्यामि कृतकार्यः सहस्त्वया नो चेत् करोषि मारीच हन्मि त्वाम् अहम् अद्य वै एतत् कार्यम् अवश्यं मे बलात् अपि करिष्यसि राज्ञः विप्रतिकूलस्थः न जातु सुखमेदते आसाद्यतं जीवित संशयः ते मृत्युः ध्रुवः हि अद्य मया विरुध्यतः एतद्यतावत् परिगण्य बुद्ध्या यद् अत्र पत्यं कुरु तथा त्वम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे ४४ सर्गः। सीतारामाभ्यां नमः।